ओम नमो भगवते वासुदेवाय। अथ चतुर्दशोऽध्यायः। परीक्षितुवाच रजस्तमस्वभावस्य ब्रह्मन् वृत्रस्य पात्मनः नारायणे भगवति कथमासीद्दृढामति। देवानां शुद्धसत्त्वानां ऋषीणां चामलात्मनां भक्तिर्मुकुन्दचरणे न प्रायेणोपजायते। रजोभिः समसंख्याताः पार्थिवैरिह जन्तवः तेषां ये केचने हन्ते श्रेयो वै मनुजादयः। प्रायो मुमुक्षवस्तेषां केचनैवदिजोत्तमा मुमुक्षूणां सहस्रेषु कश्चिन्मुच्येत सिध्यति। मुक्तानामपि सिद्धानां नारायणपरायणः सुदुर्लभः प्रशान्तात्मा कोटिष्वपि महामुने। वृत्रस्तु सकथं पापः सर्वलोकोपतापनः इत्थं दृढमति कृष्ण आसीत् संग्राम उल्बणे। अत्र न संशयो भूयान् श्रोतुं कौतूहलं प्रभो यः पौरुषेण समरे सहस्राक्षमतोषयत्। सूत उवाच परीक्षितोऽथ सम्प्रश्नं भगवान् बादरायणिः निशम्य श्रद्धधानस्य प्रतिनन्द्य वजोब्रवीद। श्रीशुक उवाच शृणुष्वावहितो राजन् इतिहासमिमं यथा श्रुतं द्वैपायनमुखात् नारदाद्देवलादपि। आसीद् राजा सार्वभौमः शूरसेनेषु वै नृपा चित्रकेतुरिति ख्यातः यस्यासीत् कामधुङ्मही। तस्य भार्या सहस्राणां सहस्राणि दशाभवन् सान्तानि कश्चापि नृपो न लेभे तासु सन्ततिम्। रूपौदार्यवयोजन्मविद्यैश्वर्यश्रियादिभिः सम्पन्नस्य गुणैः सर्वैः चिन्ता वन्ध्यापतेरभूत्। न तस्य सम्पदः सर्वा महिष्यो वामलोचनाः सार्वभौमस्य भूश्चेयम् अभवन् प्रीतिहेतवः। तस्यैकदा तु भवनम् अङ्गिरा भगवान् ऋषिः लोकाननुचरन्नेतान् उपागच्छद्यतृच्छया। तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः कृतातिथ्यमुपासीतत् सुखासीनं समाहितः। महर्षिः तमुपासीनं प्रश्रयावनतं क्षितौ प्रतिपूज्य महाराज समाभाष्येदमब्रवीत्। अङ्गिरा उवाच अपि तेनामयं स्वस्ति प्रकृतीनां तथात्मनः यथा प्रकृतिभिर्गुप्तः पुमान् राजापि सप्तभिः। आत्मानं प्रकृतिश्वद्धा निधाय श्रेय आप्नुयात् राज्ञा तथा प्रकृतयो नरदेवाहिताधयः। अपि दाराः प्रजामात्या भृत्याः श्रेण्योऽथ मन्त्रिणः पौरा जानपदा भूपा आत्मजावशवर्तिनः। यस्यात्मानुवशश्चेत् स्यात् सर्वे तद्वशगा इमे लोकाः सपाला यच्छन्ति सर्वे बलिमतन्द्रिताः। आत्मनः प्रीयते नात्मा परतः स्वत एव वा लक्षये लब्धकामं त्वां चिन्तया शबलं मुखम्। एवं विकल्पितो राजन् विदुषा मुनिनापि सह प्रश्रयावनतोभ्याः प्रजाकामस्ततो मुनिं। चित्रकेतुरुवाच भगवन् किं न विदितं तपोज्ञानसमाधिभिः योगिनां ध्वस्तपापानां बहिरन्तः शरीरिषु। तथापि पृच्छतो ब्रूयां ब्रह्मन्नात्मनि चिन्तितं भवतो विदुषश्चापि चोदितस्त्वदनुज्ञया। लोकपालैरपि प्रार्थ्याः साम्राज्यैश्वर्यसम्पदः न नन्दयन्त्यप्रजं मां क्षुत्रिकाममिवापरे। ततः पाहि महाभाग पूर्वैः सह गतं तमः यथा तरेमदुस्तारं प्रजया तद्विधेहिनः। श्रीशुक उवाच इत्यर्थितः स भगवान् कृपालुः ब्रह्मणः सुतः श्रपयित्वा चरुं त्वाष्ट्रं तुष्टारमयजद्विभुः। ज्येष्ठा श्रेष्ठा च या राज्ञो महिषीणां च भारत
नाम्ना कृतद्युतिस्तस्यै यज्ञोच्छिष्टमदाद्विजः अथाह नृपतिं राजन् भवितैकस्तवात्मजः हर्षशोकप्रदस्तुभ्यं इति ब्रह्मसुतो ययौ सापि तत्प्राशनादेव चित्रकेतोरधारयत् गर्भं कृतद्युतिर्देवी कृत्तिकाग्नेरिवात्मजम् तस्या अनुदिनं गर्भः शुक्लपक्ष इवोडुपः ववृधे शूरसेनेश तेजसा शनकैर्नृपा अथ काल उपावृत्ते कुमारः समजायत जनयन् शूरसेनानां शृण्वतां परमां मुदम् हृष्टो राजा कुमारस्य स्नातः शुचिरलङ्कृतः वाचयित्वाशिशो विप्रैः कारयामास जातकम् तेभ्यो हिरण्यं रजतं वासांस्याभरणानि च ग्रामान् हयान् गजान् प्रादाद्धेनूनाम् अर्बुदानि षट् ववर्ष काममन्येषां पर्जन्य इव देहिनां धन्यं यशस्यमायुष्यं कुमारस्य महामनाः कृच्छ्रलभ्येऽथ राजर्षेः तन ये अनुदिनं पितुः यथा निःस्वस्य कृच्छ्राप्ते धने स्नेहोऽन्ववर्धत मातुस्त्वतितरां पुत्रे स्नेहो मोहसमुद्भवः कृतद्युतेः सपत्नीनां प्रजा कामज्वरोऽभवत् चित्रकेतोरतिप्रीतिः यथा दारे प्रजावति न तथान्येषु सञ्जज्ञे बालं लालयतोऽन्वहम् ताः पर्यतप्यन्नात्मानं गर्हयन्त्योऽभ्यसूयया आनपत्येन दुःखेन राज्ञोऽनादरणेन च धिकप्रजां स्त्रियं पापां पत्युश्चागृहसम्मतां सुप्रजाभिः सपत्नीभिः दासीमिव तिरस्कृतां दासीनां कोनु सन्तापः स्वामिनः परिचर्यया अभीक्ष्णं लब्धमानानां दास्या दासीव दुर्भगाः एवं सन्दह्यमानानां सपत्न्याः पुत्रसम्पदा राज्ञोऽसम्मतवृत्तीनां विद्वेषो बलवानभूत् विद्वेषनष्टमतयः स्त्रियो दारुणचेतसः गरं ददुः कुमाराय दुर्मर्षा नृपतिं प्रति कृतद्युतिः अजानन्ती सपत्नीनामघं महत् सुप्त एवेति सञ्चिन्त्य निरीक्ष्य व्यचरद् गृहे शयानं सुचिरं बालम् उपधार्य मनीषिणी पुत्रमानय मे भद्रे इति धात्रीमचोदयत् सा शयानमुपव्रज्य दृष्ट्वा चोत्तारलोचनं प्राणेन्द्रियात्मभिस्त्यक्तं हतास्मीत्यपतद्भुवि तस्यास्तदा कर्ण्यभृशातुरं स्वरं घ्नन्त्याकराभ्यामुर उच्चकैरपि प्रविश्य राज्ञी त्वरयात्मजान्तिकं ददर्श बालं सहसा मृतं सुतं पपात भूमौ परिवृद्धया शुचा मुमोह विभ्रष्टशिरोरुहाम्बरा ततो नृपान्तः पुरवर्तिनो जना नराश्च नार्यश्च निशम्य रोदनम् आगत्य तुल्यव्यसनाः सुदुःखिताः ताश्च व्यलीकं रुरुदुः कृतागसः श्रुत्वा मृतं पुत्रमलक्षितान्तकं विनष्टदृष्टिः प्रपतन् स्खलन्पथि स्नेहानुबन्धैधितया शुचा भृशं विमूर्च्छितोऽनुप्रकृतिर्द्विजैर्वृतः पपात बालस्य सपादमूले मृतस्य विस्रस्तशिरोरुहाम्बरः दीर्घं श्वसन् बाष्पकलोपरोधतः निरुद्धकण्ठो न शशाक भाषितुम् पतिं निरीक्ष्योरुशुचार्पितं तदा मृतं च बालं सुतमेकसन्ततिं जनस्य राज्ञी प्रकृतेश्च हृद्रुजं सतीदधाना विललापचित्रधा स्तनद्वयं कुङ्कुमगन्धमण्डितं निषिञ्जति साञ्जनबाष्पबिन्दुभिः विकीर्यकेशान् विकळत्स्रजः सुतं शुशोच चित्रं कुररीव सुस्वरम् अहो विधातस्त्वमतीव बालिशो यस्त्वात्मसृष्ट्यप्रतिरूपमीहसे परेऽनुजीवत्यपरस्य या मृतिः विपर्ययश्चेत्त्वमसि ध्रुवः परः
नहि क्रमश्चेदिह मृत्युजन्मनोः शरीरिणामस्तु तदात्मकर्मभिः यस्नेहपाशो निजसर्गवृद्धये स्वयं कृतस्ते तमिमं विवृश्चसि त्वं तातनार्हसि च मां कृपणामनाथां त्यक्तुं विचक्ष्व पितरं तव शोकतप्तम् अञ्जस्तरेम भवदा प्रजदुस्तरं यद्ध्वान्तं न याह्य करुणेन यमेन दूरम् उत्तिष्ठतात त इमे शिशवो वयस्याः त्वामाह्वयन्ति नृपनन्दन संविहर्तुं सुप्तश्चिरं ह्यशनया च भवान् परीतो भुङ्क्ष्वस्तनं पिबशुचो हरनः स्वकानाम् नाहं तनूज ददृशे हतमङ्गलाते मुग्धस्मितं मुदितवीक्षणमाननाब्जं किं वा गतोऽस्य पुनरन्वयमन्यलोकं नीतो घृणेन न शृणोमि कला गिरस्ते श्रीशुक उवाच विलपन्त्या मृतं पुत्रं इति चित्रविलापनैः चित्रकेतुर्भृशं तप्तो मुक्तकण्ठोरुरोदः तयोर्विलपतोः सर्वे दम्पत्योस्तदनुव्रताः रुरुदुः स्म नरा नाड्यः सर्वमासीदचेतनम् एवं कश्मलमापन्नं नष्टसंज्ञमनायकं ज्ञात्वाङ्गिरा नाम मुनिः आजगाम सनारदः श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे षष्ठस्कन्धे चित्रकेतुविलापो नाम चतुर्दशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।